नमः संस्कृतप्रियेभ्यः सर्वेभ्यः अपि दर्शकेभ्यः। अद्य वार्तावल्याः साक्षात्कारसरण्यां कश्चन विशिष्टः प्रतिभासम्पन्नः बालकः यः संस्कृतसम्भाषणे विशेषतः पटुः अस्ति सः उपस्थितः अस्ति। तस्य नाम अस्ति वृषवर्धन शर्मा इति। स्वागतमस्ति वृषवर्धन वार्तावल्यां। नमो नमः। कथमस्ति? सर्वं सम्यक्? सर्वं सम्यक् अस्ति। अस्तु, सर्वादौ अहं ज्ञातुकामः, संस्कृतविषये कथं भवान् सर्वादौ रुचिमान् जातः? मम मातापितरौ सङ्कल्पितवन्तौ यत् विद्या संस्कारेण विना अर्थहीना। अस्तु। गुरुकृपा प्रसादात् तथा भगवत्कृपा प्रसादात् मम गीतायां रुचिः उत्पन्ना। अस्तु। शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। एतत् श्लोकः अस्ति षष्ठोऽध्यायस्य 1:41 श्लोकः। नूनम्। अस्तु, तर्हि रुचेः वर्धनं कथं नाम पितरौ कृतवन्तौ वा विशेषतः? आम्, पितरौ कृतवन्तौ। ते मां श्लोकान् पाठितवन्तौ। यथा यदा अहं प्रातः उठामि, प्रातः जागरणं करोमि, तदा अहं करतलानां दर्शनं करोमि। तथा अहम् एकं श्लोकं वदामि। कः श्लोकः सः? सः श्लोकः अस्ति, कराग्रे वसते लक्ष्मी, करमध्ये सरस्वती, करमूले स्थिते गौरी, प्रभाते करदर्शनम्। सर्वाधिकं नाम रोचकं शास्त्रं किं भवदृशा? मम तु गीता एव रोचते। अनन्तरं नवमोऽध्यायस्य 27तमः श्लोकः अस्ति, यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। सम्यक्। अहं पृच्छामि, वस्तुतः तत्र 700 श्लोकाः सन्ति। नाम सर्वेषां श्लोकानां स्मरणम् अस्ति वा? आम्, सर्वेषां श्लोकानां। बहु सम्यक्। तर्हि अहं श्लोकं वदामि। कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। अग्रे किमस्ति? ऋते पित्वान् न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः। 11 द्वित्रिंशत्तमः श्लोकः अस्ति। भवान् जानाति वा, राबर्ट् ओपन्हैमर् इति महावैज्ञानिकः आसीत्। तं वयं फादर् आफ् एटॉमिक् बॉम्ब इति नाम्ना अपि जानीमः। यदा लिटल बॉय इति एटॉमिक बॉम्ब हिरोशिमा इत्यस्य उपरि विस्फोटनं तस्य अभवत्, तदा राबर्ट् ओपन्हैमर् एतं श्लोकम् अवदत्, कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः, ऋते पित्वान् न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः। सम्यक्। अपरमपि श्लोकं कदाचित् सः स्मृतवान् आसीत्, दिवि सूर्यसहस्रस्य। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता, यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः। एतस्य कदा स्मरणमासीत् तस्य? यदा ट्रिनिटी टेस्ट् इति अभवत्। निर्माणक्रमे सर्वादौ निर्माणक्रमे तस्य टेस्ट् अभवत्, न्यूक्लियर् बाम्ब्। तदा सः एतं श्लोकं स्मृतवान्। एवं, बहु सम्यक्, सर्वं स्मरति भवान्। अतः विज्ञानक्षेत्रे अपि अधिका रुचिः अस्ति, एवं प्रतीयते। तर्हि अन्ये के वैज्ञानिकाः ये नाम भगवद्गीतया प्रभाविताः जानाति? ऐन्स्टैन्, अल्बर्ट् ऐन्स्टैन्, तथा स्वामी विवेकानन्द। वैज्ञानिकः तु न आसीत्, किन्तु महापुरुषः। सः अपि पूर्णां भगवद्गीतां स्मृतवान् आसीत्। बहु सम्यक्। तस्य प्रियं श्लोकम् आसीत्, बुद्धियुक्तो जहातिः उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम्। सम्यक्। द्वितीयोऽध्यायस्य 50तमः श्लोकः अस्ति। तस्य अन्तिमपादं योगः कर्मसु कौशलम् इति IAS अकाडेमी, NIT गोरख्पुर, IIM कोझिकोड, IIT खड़गपुर एतेषां संस्थानां ध्येयवाक्यमपि अस्ति। सत्यं सत्यं। नाम सर्वत्र भगवद्गीतायाः प्रभावः नाम परिलक्ष्यते। एतदतिरिच्य तावत् वदतु यत् वस्तुतः
संस्कृतविषये नाम श्रीमद्भगवद्गीतायाः प्रभावः तु अस्ति एव, परन्तु भगवद्गीतां कः जानाति अधिक नाम विशेषतः कः जानाति, यः व्याकरणमपि जानाति। तर्हि भवान् संस्कृतं शुद्धं भाषते, तर्हि एतदर्थं व्याकरणं कदाचित् अधीतवान् वा, व्याकरणग्रन्थं? व्याकरणग्रन्थं तु न अधीतवान्, किन्तु अहम् अष्टाध्यायी जानामि। अस्तु, अष्टाध्यायी ग्रन्थं जानाति। तर्हि तत्र कति सूत्राणि सन्ति? चतुर्सहस्राणि। उपचतुर्सहस्र सूत्राणि सन्ति, सत्यं। तर्हि नाम विशिष्टं सूत्रं स्मरति? बहूनि सूत्राणि सन्ति, किन्तु तद् बहु चलति, बहु लाङ्ग् अस्ति तत्। बहु लम्बायमानानि सूत्राणि सन्ति। तर्हि एकं तद् वदामि। जानपद कुण्डगोण स्थल भाज नाग काल नील कुश कामुक कबराद् वृत्यमत्रावपना कृत्रिमा श्राणा स्थौल्य वर्णानाच्छादना योविकारक मैथुनेच्छा केशवेशेषु इति सूत्रमस्ति। बहु सम्यक्। एतस्य अर्थमपि जानाति? किमस्ति तत्र? शब्दानां परिगणनम् अस्ति न तत्र? जानपद कुण्ड गोण स्थल भाज नाग काल नील, तत्र बहूनि पदानि सन्ति। बहूनि पदानि सन्ति, सत्यं। तर्हि एतेषां निपातनं विधीयते अथवा कथञ्चित् सिद्धिः कथं भवति एतत् निरूप्यते। भवतु, तर्हि अष्टाध्यायी ग्रन्थविषये अपि भवान् जानाति। इदानीं भगवद्गीतायाः विषये पुनरपि चर्चां कुर्मः। वस्तुतः कालोऽस्मि लोकक्षयकृत् प्रवृद्धो यत्र नाम श्लोकः अपि भवता श्रावितः सम्पूर्णः। तर्हि तत्र एवमस्ति प्रवृत्तः, प्रवृत्तः इति पदमस्ति। प्रवृत्तः इति पदस्य कोऽर्थः तत्र? कः प्रवृत्तः अस्ति? भगवान् लीनः तत् लोकान् समाहर्तुम् अस्मिन् काले भगवान् वदति तस्मिन् कर्मणि लीनः सः। अस्तु, सः यः स्वयं कालभूतः महाकालस्वरूपः भगवान् श्रीकृष्णः। अग्रे अपि अस्ति समाहर्तुम् इति पदमस्ति। समाहर्तुम् इत्यस्य कोऽर्थः तत्र? प्रकृतिः, प्रत्ययः, एतत् सर्वं जानाति भवान्? तत्र का प्रकृतिः अस्ति, कः प्रत्ययः? सम अनन्तरम् आद्वौ प्रत्ययौ। आम्, प्रत्ययौ उपसर्गौ वा? उपसर्गौ हर् इति धातुः। हर् इति धातुः। अनन्तरं तुमुन् इति प्रत्ययः अस्ति। बहु सम्यक्। तर्हि एतत् सर्वं नाम कश्चित् अध्यापकः अध्यापितवान् वा अथवा स्वयमेव ज्ञातवान्? स्वाध्यायः एव, अध्यापकः न अध्यापितवान्। एवं। तर्हि इदानीं कस्यां कक्षायां पठति भवान्? अहं चतुर्थकक्षायां पठामि। तर्हि तत्र तु नाम तत्र भिन्नरीत्या पाठनं भवति, एतत् सर्वं तु न पाठ्यते? सर्वं स्वतः एव जानाति वा? आम्, स्वतः अहं स्वाध्यायं करोमि। बहु। श्रीमद्भगवद्गीतायां श्लोकः अस्ति, मदनुग्रहाय परमं गुह्यमध्यात्मसंयुतम्। अग्रे किमस्ति तस्मिन् श्लोके? मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। मोहोऽयं विगतो मम। अत्र उक्तमस्ति त्वयोक्तं। त्वयोक्तं नाम कः? त्वया उक्तं, भगवता उक्तं। भगवता उक्तम्। अर्जुनः वदति त्वया उक्तं। त्वया इति कथम् उक्तं? भगवान् अस्ति श्रीकृष्णः, त्वया इति नाम सः कनिष्ठः भवति तथा एवं? अर्जुनस्य सखा एव अस्ति। यदा अर्जुनः तद् उक्तवान् तदा भगवान् विश्वरूपदर्शनं न दत्तवान्, ततः अर्जुनं न ज्ञातवान् यत् भगवान् विश्वरूपः अस्ति। अस्तु, तर्हि मैत्रीभावेन मैत्रीभावेन सः त्वम् इति उक्तवान्। बहुशः तत्र उक्तवान् श्रीमद्भगवद्गीतायां। किन्तु 12 तथा तस्य अनन्तरं किं त्वशब्दः इति नास्ति एव। यतः अर्जुनः तत् विश्वरूपदर्शनं कृतवान् खलु, तदानीं ज्ञातवान् एतत् एषः भगवान् अस्ति। आम् आम्। 11.41 एकादशोऽध्यायस्य 1:44 श्लोके अपि वदति, सखेति मत्वा प्रसभम्य दुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानन्तवेदं मया प्रमादात् प्रणयेन वापि। तस्य तस्य अर्थः सखा इति मत्वा सः त्वम् इत्यादि पदेन सम्बोधितवान् भगवान्
सः वदति हे कृष्ण हे यादव हे सखा इति आम्। अजानता अहं न महिमानं। ज्ञातवान् अजानता महिमानन्तवेदं मया प्रमादात् प्रणयेन वापि प्रमादात् उक्तं वा प्रणयेन वापि वा प्रेम्णा स्नेहेन वा यदुक्तं आम्। तत्सर्वम् असङ्गतम् इति। भवान् तावत् लिपिषु तत्र एतस्य ग्रन्थस्य नाम ये श्लोकाः सन्ति तेषां समेषां लेखनमपि करोति। कथं नाम प्रेरणं जातं यत् एतस्यां लिप्यां लेखनीयं परस्यामपि लिप्यां लेखनीयम् इति? अहं तु एकादशेषु लिपिषु लिखितवान् ते सर्वे भारतस्य लिप्याः एव सन्ति। अतः अहं चिन्तितवान् नरेन्द्रमोदी वर्याय समर्पितुं। बहु सम्यक्। तर्हि नूनं भवदीया इच्छा पूर्णा स्यात् इति अहम् अभिलषे। भवान् एवं संस्कृतं जानाति? आम्। संस्कृतं पठति अपि स्वपक्षतः पठति? आम्, अन्ये तु तत्र इतस्ततः गत्वा पठन्ति विद्यालये विश्वविद्यालये गत्वा पठन्ति। तर्हि एवं रीत्या संस्कृतं ज्ञात्वा अग्रे किं कर्तुम् इच्छति? तस्य परिवर्तनं भवति। यदा अहम् एर् शो दृष्टवान् ततः मम रुचिः फैटर् पैलट् इत्यस्मिन् उत्पन्ना। इदानीम् अहं फिजिक्स् केमिस्ट्री बायोलजि एतेषाम् अध्ययनं करोमि। अतः मम सैन्स् मध्ये रुचिः उत्पन्ना। अतः अहं सैन्टिस्ट् भवितुम् इच्छामि भविष्ये। एवं बहु सम्यक्। किन्तु तत् संस्कृतेः आधारः एव तत्र भविष्यति। सत्यं। क्रीडाक्षेत्रेण रुचिः अस्ति? यतोहि बालाः क्रीडाक्षेत्रे तु रुचिः अस्ति एव। अहं सायङ्काले बास्केट्बाल् क्रीडितुं गच्छामि। एवं क्रिकेट् क्रीडां न क्रिकेट् तत्र प्रियः क्रीडकः कश्चन? विराट् कोहली आसीत्, इदानीं सः रिटैर् अभवत्। अथ तथा सचिन् तेण्डुल्कर् सः अपि बहु कीर्तिम् कीर्तिं अर्जितवान्। तस्य बहु कीर्तिः आसीत्। कथं कीर्तिः अभवत्? अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अभ्यासेन एव डिस्ट्राक्षन् न भवेत्। फोकस् अवधानम् इति भवेत्। यदि अवधानं न स्यात् तर्हि भवान् सफलं भवितुं न अर्हति। आम्, सफलः न भवितुम् अर्हति। बहु सम्यक्। पुनरपि शुभकामनाः। अग्रे तावत् वर्धताम्। भावी विद्वान् इदानीमेव विद्वान् अस्ति भवान्। इतोपि अधिकप्रयत्नं करोतु भवान्। इतोपि तावत् संस्कृतं तत्र उन्नयतु। अस्तु, नमो नमः। धन्योऽस्मि अहम्।